हनुमत्कवचं गन्धमादनशैलस्य पुण्डस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति बालखिल्यादयो देवा सदेवौघा महर्षयः आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्माण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत्परमादरात् एवं ब्रह्मात्मजं ब्रह्मन् नेतावत् कथयश्वनः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभम् सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मिता परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रयी मदनुग्रह एवैषा यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठो अहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरि ओं विनियोगः अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानिति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रं न्यासः अंजनासूनवे नमः इति हृदये रुद्ररूपाय नमः शिरसि स्वाहा वायुसुतायेति शिखायै वषट् अग्निगर्भाय नमः कवचाय हुं रामदूताय नमः नेतत्रयाय वौषट् ब्रह्मास्त्रम्भनायेति अस्त्राय फट् ध्यानं ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहम् देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालंकृतम्। अब कवच का पाठ आरंभ करें। प्राच्यां वज्रतनु पातु आग्नेयाम् अग्निनाजितः याम्यां पात्वञ्जनीपुत्रो लोकग्नापिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीशं पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधकः। इस मंत्र का जप करें। श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानिमं साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभु कर्णौ पातु प्रकर्णस्यास्तथाक्षिण्ड्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलेः पातु रामस्य वर्णाङ्गुल्यधारकः नखान्नखायुधः पातु कङ्कणी भजनस्तनौ वक्षः पात्वमसभक्षग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्मा नाभस्य निजशक्तिमान्
पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरोपातहितस्योरुभञ्जनो ग्रामसत्वरः स्थूलं जङ्घाक्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तत्पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहयध्वंसी रोमकोपानि पातु मे अन्ये पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्का वनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्रौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर। अब कवच का पाठ आरंभ करें। प्राच्यां वज्रतनु पातु आग्नेयाम् अग्निनाजितः याम्यां पात्वञ्जनीपुत्रो लोकग्नापिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीशं पातु पातु यत्नेन नान्यथा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णौ पातु प्रकर्णस्यास्तथाक्षिण्ड्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुल्यधारकः नखान्नखायुधः पातु कङ्कणी भजनस्तनौ वक्षः पात्वमसभक्षग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्मा नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरोपातहितस्योरुभञ्जनो ग्रामसत्वरः स्थूलं जङ्घाक्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तत्पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहयध्वंसी रोमकोपानि पातु मे अन्ये पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्का वनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्रौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णौ पातु प्रकर्णस्यास्तथाक्षिण्ड्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुल्यधारकः नखान्नखायुधः पातु कङ्कणी भजनस्तनौ वक्षः पात्वमसभक्षग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्मा नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु
गुह्यं गुह्यस्त्वलिङ्गकः औरोपातहितस्योरुभञ्जनो ग्रामसत्वरः स्थूलं जङ्घाक्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तत्पादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहयध्वंसी रोमकोपानि पातु मे अन्ये पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्का वनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्रौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णौ पातु प्रकर्णस्यास्तथाक्षिण्ड्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुल्यधारकः नखान्नखायुधः पातु कङ्कणी भजनस्तनौ वक्षः पात्वमसभक्षग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः औरोपातहितस्योरुभञ्जनो ग्रामसत्वरः स्थूलं जङ्घाक्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तत्पादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहयध्वंसी रोमकोपानि पातु मे अन्ये पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्का वनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्रौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णौ पातु प्रकर्णस्यास्तथाक्षिण्ड्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुल्यधारकः नखान्नखायुधः पातु कङ्कणी भजनस्तनौ वक्षः पात्वमसभक्षग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः औरोपातहितस्योरुभञ्जनो ग्रामसत्वरः स्थूलं जङ्घाक्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तत्पादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहयध्वंसी रोमकोपानि पातु मे अन्ये पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय
जले ग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्रौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णौ पातु प्रकर्णस्यास्तथाक्षिण्ड्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुल्यधारकः नखान्नखायुधः पातु कङ्कणी भजनस्तनौ वक्षः पात्वमसभक्षग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्मा नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरोपातहितस्योरुभञ्जनो ग्रामसत्वरः स्थूलं जङ्घाकसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तत्पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहयध्वंसी रोमकोपानि पातु मे अन्ये पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्रौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णौ पातु प्रकर्णस्यास्तथाक्षिण्ड्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुल्यधारकः नखान्नखायुधः पातु कङ्कणी भजनस्तनौ वक्षः पात्वमसभक्षग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्मा नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरोपातहितस्योरुभञ्जनो ग्रामसत्वरः स्थूलं जङ्घाकसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तत्पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहयध्वंसी रोमकोपानि पातु मे अन्ये पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्रौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णौ पातु प्रकर्णस्यास्तथाक्षिण्ड्यक्षसंहरः हनुमान् मे हनु पातु
नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुल्यधारकः नखान्नखायुधः पातु कङ्कणी भजनस्तनौ वक्षः पात्वमसभक्षग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरोपातहितस्योरुभञ्जनो ग्रामसत्वरः स्थूलं जङ्घाक्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तत्पादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहयध्वंसी रोमकोपानि पातु मे अन्ये पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्का वनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्रौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभु कर्णौ पातु प्रकर्णस्यास्तथाक्षिण्ड्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुल्यधारकः नखान्नखायुधः पातु कङ्कणी भजनस्तनौ वक्षः पात्वमसभक्षग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरोपातहितस्योरुभञ्जनो ग्रामसत्वरः स्थूलं जङ्घाक्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तत्पादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहयध्वंसी रोमकोपानि पातु मे अन्ये पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्का वनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्रौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभु कर्णौ पातु प्रकर्णस्यास्तथाक्षिण्ड्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुल्यधारकः नखान्नखायुधः पातु कङ्कणी भजनस्तनौ वक्षः पात्वमसभक्षग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्
पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरोपातहितस्योरुभञ्जनो ग्रामसत्वरः स्थूलं जङ्घाक्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तत्पादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहयध्वंसी रोमकोपानि पातु मे अन्ये पातु हितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्का वनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्रौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभु कर्णौ पातु प्रकर्णस्यास्तथाक्षिण्ड्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुल्यधारकः नखान्नखायुधः पातु कङ्कणी भजनस्तनौ वक्षः पात्वमसभक्षग्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्मा नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरोपातहितस्योरुभञ्जनो ग्रामसत्वरः स्थूलं जङ्घाक्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्तत्पादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाहयध्वंसी रोमकोपानि पातु मे अन्ये पातु हितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्का वनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्रौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेत् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर इति हनुमत्कवचं सम्पूर्णं श्रीहनुमानार्पणमस्तु।